श्रीहरये नमः। प्रथमस्कन्धः अथ एकोनविंशोऽध्यायः। सूत उवाच महीपतिस्त्वत तत्कर्म गर्ह्यं विचिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निराकसि ब्रह्मणि गूढतेजसि ध्रुवं ततो मे कृतदेवहेळनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामं त्वगनिष्कृताय मे यथा न कुर्यां पुनरेव मद्दा अद्यैव राज्यं बलमृद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत् पापीयसी धीर्द्विज देवगोभ्यः स चिन्तयन्नित्तमता शृणोद्यतां मुनेः सुतोक्तो निवृत्तिस्तक्षकाख्यः स साधुमेनेन चिरेण तक्षकानलं प्रसक्तस्य विरक्तिकारणम् अतो विहाय ममं च लोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामधिमन्यमान उपाविशत्प्रायममर्त्यनद्यां या वै लसत् श्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेन्वभ्यधिकाम्बुनेत्री पुनातिलोकानुभयत्र शेषान् कस्तां न सेवेत मरिष्यमानः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां दद्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः स शिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्र वसिष्ठश्च्यवनः शरद्वान् अरिष्टनेमिर्भृहुरङ्गिराश्च पराशरोगादिसुतोतराम उतत्य इन्द्रप्रमदेद्भवाहौ मेधादितिर्देवल आर्ष्टिशेनो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिः द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्याः राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् अभ्यर्च्य राजा शिरसा ववन्दे सुकोपविष्टेष्वततेषु भूयः कृतप्रणामस्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उपस्थितोऽग्रेऽभिगृहीतपाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचाद् दूराद्विसृष्टं बत गर्ह्यकर्म तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहेष्वभीक्ष्णं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमाशु दत्ते तम्मोपयातं प्रतियन्तु विप्रा गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टगुहकस्तक्षको वा दशत्वलं गायत विष्णुगाताः पुनश्च भूयाद् भगवत्यनन्ते रतिप्रसङ्गश्च तदाश्रयेषु महत्सु याम् उपयामि सृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राजाद्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुतन्यस्तभारः एवं च तस्मिन्नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्गाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुहुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागताये प्रशस्य साद्विद्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपं न वा इदं राजर्षिवर्यचित्रो भवत्सु कृष्णं समनोव्रतेषु येद्यासनं राजकिरीटजुष्टं
सद्यो जहुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेद्य कळेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवतः प्रधानः आश्रुत्य ददृशिगणवचः परीक्षित् समं मदुच्युत् गुरुचाव्यलीकम् आभाषतैनानभिनन्द्य युक्तान् शुश्रूषमानश्चरितानि विष्णोः समागता सर्वत एव सर्वे वेदायता मूर्तिधरास्त्रिपृष्ठे नेहातवामुत्र च कश्चनार्थ ऋते परानुग्रहमात्मशीलं ततश्च वः पृच्छमिमं विपृच्छे विश्रव्य विप्रा इति कृत्यतायां सर्वात्मना म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृषताभियुक्ताः तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामठमानो नवेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो वृतश्च पालैरवधूतवेषः जय बोलो शुकाचार्य भगवान की जय। तं द्वयष्टवर्षं सुकुमारपादकरोर्बाह्वंस कपोलगात्रं चार्वायताक्षोन्नसतुल्यकर्ण सुब्रूवाणनं कम्बुसुजातकण्ठं निगूढचत्रुं पृथुतुङ्गवक्षसं आवर्तनाभिं वलिवल्गूतरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभं श्यामं सदा पीच्य वयोङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयश्वासनेभ्यः तल्लक्षणज्ञा अपि गूढवर्चसं स विष्णुरातोदितय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधा स्त्रियोर्बका मघासने सोपविवेशपूजितः ससंवृतस्तत्र महान् महीयसां ब्रह्मर्षिराजर्षिदेवर्षिसङ्गैः व्यरोचतालं भगवान् यतेन्दुः ग्रहर्क्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्ना वहितकृताञ्जलिः नत्वा गिरासून् हृतयान्वपृच्छत् परीक्षिदुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याक्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाः कृताः येषां संस्मरणात् पुंसां सद्यः शुद्ध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेय प्रीत्यर्थं तद्गोत्रस्यात्तबान्धवः अन्यथा ते अव्यक्तगतेः दर्शनं नः कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमतो जप्यं यत्कर्तव्यं निर्भिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययो नूनं भगवतो ब्रह्मन् गृहेषु गृहमेदिनां न लक्ष्यते ह्यवस्थानम् अपि गोदोहनं क्वचित् सूत उवाच एवमाभाषितः पृष्टः स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनं नाम 19विंशोऽध्यायः इति प्रथमस्कन्धः समाप्तः। श्रीहरये नमः।